सायङ्काले वयम् अभयाञ्जनेयमन्दिरं गतवन्तः। अत्र पश्यन्तु, मारुतेः मूर्तिः कियत् बृहदस्ति इति। मन्दिरं परितः लघु उद्यानमस्ति। अत्र पश्यन्तु मित्राणि, सुन्दराणि पुष्पाणि विकसितानि सन्ति। तदनन्तरं वयम् अणुमन्त्रालयम् आगतवन्तः। अत्र मन्दिरस्य द्वारं पिहितमस्ति। अतः वयं मन्दिरं परितः प्रदक्षिणमेकं कृत्वा नमनं कृत्वा पुनः मन्त्रालयमठम् आगतवन्तः। अद्य अत्र ज़ी कन्नडवाहिन्याः श्रीराघवेन्द्रमहात्मे इति धारावाहिन्याः नट्यः नटाः च श्रीराघवेन्द्रस्वामिनः दर्शनार्थम् आगतवन्तः सन्ति। तान् परितः जनसम्मर्दः अस्ति, पश्यन्तु।